शुक्लांबरधरं विष्णुं शशिभण्डं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नापशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यस्य द्विरथभक्त्राद्याः पारिषद्याः परश्शतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे वैशम्वायन उवाच श्रुत्वा धर्मानशेषेण भावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन् नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायं स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्तं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरत्येन्दरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणम् पवित्राणां पवित्रञ्जो मङ्गलानां च मङ्गलम् दैवतं देवदानां च भूतानाञ्जो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसाबाहृदयन्तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम्
अनेकरूपदैत्यान्तम् दबामि पुरुषोत्तमम्। अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णुः परमात्मा श्रीमन्दारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनः स्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खभृन्दन्दके चक्रेति कीलकम् शार्ङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोऽभ्यजिति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामपारायणे विनियोगः ध्यानम् क्षीरोदन्मत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुग्धपीयूषवर्षैः आनन्देनः पुनीया दरिनलिनगदा शङ्खपाटिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कण्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वासोऽयमब्धिः अन्तःस्थम् यस्य विश्वम् सुरनरखगगो भोगि गन्धर्वदैत्यैः चित्रम् रम्रम् व्यतेतम् त्रिभुवनवपुषम् विष्णुमीशम् दमामि। ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघभण्डम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्ध्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्गम् कौस्तुभोद्भासिताङ्गम् पुण्डोपेतम् पुण्डरीकायताक्षम् विष्णुम् वन्दे सर्वलोकैकनाथम् सशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसीरुहे क्षणम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेमसिंहासनोपरि आसीदमम्बुदश्चापमायताक्षमलङ्कृतम् चन्द्रादनम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभावाभ्याम् सहितम् कृष्णमाश्रये ॐ विश्वस्मै नमः। ॐ विश्वम् विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च भूतानाम् परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरदेव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भोः शम्भुरादित्यः पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः
विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुभ्राम पवित्रम् मङ्गलम् परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेजात्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःश्रुतिश्रवाः अमृतः शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेद वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्योहश्चतुर्द्रंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगतादिजः अनघो विजयो जेता विश्वजोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगे वीरः माधवो मधुः अतीन्द्रियो महाबाजो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महादिधृत् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्द गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपन्नो भुजगोत्तमः हिरण्यनाभस्तु तपाः पद्मनाभः प्रजापतिः अमृत्यः सर्वधृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजोदम्बर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः सृग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणे श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्दह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नीकरोपो बृहद्रोपश्यपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः
अमृतांशोद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनानलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगातिकृद्युगावर्तानेकभाजा महाशनः अदृश्याद्यक्तरूपश्च सहस्रजितनन्तजित् इष्टाविशिष्टश्चिष्टेष्टः शिखण्डीनहुषा वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षराराहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायाव्यवस्थानः संस्थानस्थानदो ध्रुवः परर्ध्यः परमस्पष्टस्तुष्टः पुष्टसुभेक्षणः रामो विरामो विरतो मार्गो नेजो नयो नयः वीरः शक्तिमताम् श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्ना व्याप्ता वायुरथोऽक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानः प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकाश महाभोग महाधनः अनिर्विण्णस्थविष्टोभोर्धर्मयोपो महामखः नक्षत्रमेभिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञजिज्यो महेज्यश्च क्रतुः सत्रम् सताम् गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहराजितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापे नैकात्मानैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मगुद्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गर्भस्तनेभिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरागापतिर्गाप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपामृतपः सोमः पुरुजित्पुरुषत्तमः विनयोजयः सत्यसन्धो दासार्हः सात्वताम् पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः
अम्भो निधिरनन्तात्मा महोदधिषयोऽन्तकः भजो महार्घस्वभाव्योजिता मित्रः प्रमोदनः आनन्दोऽनन्दनोऽनन्दश्चत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराः गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वर्णो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनबाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणोद्यमिडप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामधिर्वाडम्भेशदम्भिषक् सन्न्यासकृच्छभश्चान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितागोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा सङ्क्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीवान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतः स्थिरः भूषजो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मादर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्च वपुर्विष्णुर्वीरानन्तो धनञ्जयः ब्रह्मण्डा ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञोद्ब्राह्मणप्रियः महाक्रमो महाकर्म महातेज महोरगः महाक्रतुर्महायज्ज्वा महायज्ञो महाहविः स्तव्यस्तवः प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूर्वजिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकर वसुरेता वसुप्रदः वसुप्रद वासुदेव वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेना यदुःश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवः कक्किम् यत्त्वत्तदमनुत्तमम् लोकबन्धुर्लोकनाथ माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गावराङ्गश्चन्दनाङ्गजी वीरः विषभः शून्यो घृताशीरचलश्चलः
अमाने बान दो बान्य लोक स्वामी त्रिलोक धृत सुमेधा मेध जो धन्य सत्य मेधा धरा धरा ओम तेज वृषोद्युतिधर सर्वशस्त्र भृतां वरः प्रग्रह निग्रह व्यग्र नैक श्रृंगा गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्योहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्ग दुरावासो दुरारिह शुभांगो लोकसारंग स्तुतं तुस्तंतु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दरः रत्ननाभः सुलोचनः अर्कावाजसनः शृङ्गे जयन्तः सर्वविद्यये सुवर्णबिन्दुरक्षाभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्ता महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशामृतवपः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्राधो दुम्बरोऽश्वत्थस्त्राणो रान्धनिषूदनः सहस्रार्चिः सप्त जिह्वः सप्तैधाः सप्तवाहनः अमूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूल गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्त्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगे योगेशः सर्वकामदः आश्रमश्रमणः क्षामः सुपन्नो वायुवाहनः धनुर्धरा धनुर्वेद दण्डा दमयिता दमः अपराजितः सर्वसः नियन्ता नियमो यमः सत्तवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होऽर्हः प्रियकृत्प्रीति वर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हृत भुग् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तोहुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णस्तदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्ति कृत्स्वस्तिः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिकः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्ष दक्षिणः क्षमिणां वरः विद्वत्तमो वेतभयः पुण्यः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रणाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रागभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भोर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणम् प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः
यज्ञो यज्ञपतिर्यज्ञ्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यबन्धबन्धात एव च आत्मजो निःस्वयम् जातो वैखानः सामगायनः देवकेनन्दनः स्रष्टा क्षितेशः पापनाशनः शङ्खभृन्नन्दकीचक्रे शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षाभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधवोम् नमजिते भुनबाले गदेशार्ङ्गे शङ्खे चक्रे च नन्दके श्रीमान्नारायणो विष्णुर्वासुदेवाभिरक्षतो वनमाले गदेशाङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवाभिरक्षतो वनबाले गदेशाङ्गे शङ्खे चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवाभिरक्षतो वासुदेवोऽभिरक्षत्वम् नमजिते इति दङ्कीर्तनीयश्च केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् य इदम् शृणुजाम् नित्यम् यश्चाभिपरिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणस्यात् क्षत्रियो विजये भवेत् वैश्यो धनसमृद्धः स्यात् क्षोद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्ममर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे चाप्नुयात् प्रजाम् भक्तिमान् यस्तदोत्थाय श्रुतिस्तद्गतमानसः सहस्रम् वासुदेवस्य नाम् दामेतत्प्रकीर्तयेत् यशः प्राप्नोति विपुलम् ज्ञाति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्य रागाद्युतिमान् बलरूपगुणान्वितः रागाद्दामुच्यते रागाद्बद्ध्वामुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरश्चाशुः पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा जाति ब्रह्म सनातनम् न वासुदेवभक्तानामशुभम् विद्यते क्वचित् जन्ममृत्युजराव्याधिभयम् नैवोपजायते इमम् स्तवमधेयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्तिश्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च वात्सल्यम् न लाभो नाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे द्योस्त चन्द्राकनक्षत्रखन्दिशोभोर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् स यक्षोरगराक्षसम् जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धिः सत्त्वम् तेजाबलम् धृतिः वासुदेवात्मकाम्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमम् परिकल्पते
आचार प्रभवो धर्मो धर्मश्च प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेजं जगं नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्यजिच्छेत् पुरुषः श्रेयः प्राप्नुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं नते यान्ति पराभव ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दना श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय ॐ नमजिते व्यास उवाच वासनाद्वासु देवस्य वासितं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नमजिते पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम राम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम राम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरारुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिण ॐ नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्व्ययो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् परित्राणाय साधूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्तविषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि।